जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। पञ्चमोऽध्यायः कर्मसन्न्यासयोगः नवविंशतितम श्लोकः। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ गीताचार्यः श्रीकृष्णपरमात्मा अर्जुनसमेतम् अस्मान् सर्वान् कर्मसन्न्यासयोगं शिक्षयति। परमात्मा वदति, अर्जुन त्वया सह एवं सम्भाषणं करोमि, अहं कः इति त्वया ज्ञातव्यम्। सर्वैः कृतानां यज्ञतपसां भोक्तारं माम् अवगच्छ, तेषां कर्मानुसारं कर्मफलानि प्रयच्छामि। अर्जुन त्वया सह यः सम्भाषणं करोति सः अहमेव सर्वलोकमहेश्वरः अस्मि इति त्वम् अवगच्छ। अर्थात् ईश्वरः प्रत्येकस्मिन् लोके भवति, अहं सर्वेश्वराणाम् ईश्वरो महेश्वरो अस्मि। तदेव न अर्जुन, अस्मिन् सृष्टौ अहं सर्वभूतानां सुहृदस्मि। अर्जुन एवं मम प्रभावः, अहं कुत्र अस्मि? अहम् अत्रैव अस्मि, तव समीपे त्वया सम्भाषणं कुर्वन् अस्मि। अपि च त्वत्सदृशम् अहं सर्वेषां हृदि वसामि। अहमेव तव आप्तमित्रमस्मि, तव हिताय सर्वाः प्रयच्छामि। मयि दृढविश्वासः करणीयः अर्जुन। मम उपदेशान् अनुसृत्य मम कृते अर्थात् भगवतः कृते इति विचिन्त्य मयि दृढविश्वासेन नियमितस्वकर्माणि कर्मफलमनिच्छन् करोषि चेत् तत् कार्यं सुलभं भवति। तदेव मम आधिपत्यम् अस्ति। मां समर्पयित्वा यदा त्वं स्वकर्माणि करोषि तदा कर्मकरणे किमपि कष्टं न अनुभवसि, परन्तु कर्म कर्तुं सन्तुष्टो भवसि। मम प्रभुत्वम् अवगच्छसि तथा मम समीपस्थः असि इति त्वम् अनुभवसि। यदा त्वं सम्पूर्णविश्वासेन मम प्रभुत्वे अचञ्चलश्रद्धया मां यज्ञतपसां भोक्तारं सर्वभूतानां महेश्वरं सर्वभूतानां सुहृद् इति अवगच्छसि तथा सर्वोत्तम परमो भगवान् एव मम आप्तमित्रम् इति विश्वासं कृत्वा मम कृते सर्वाणि कार्याणि करिष्यसि तदा त्वं परमसुखम् अनुभवसि। अर्जुन, यदा त्वम् एवं कर्तुम् आरभसे तव सुखस्य अभावः न भविष्यति। त्वं परमं शान्तिं प्राप्स्यसि तथा सदा सन्तुष्टो आनन्दो च भविष्यसि अर्जुन। एवं श्रीकृष्णपरमात्मा अस्मान् सर्वान् शान्तिं सुखं च प्राप्तुं सरलम् अद्भुतं च विधिम् उपदिशति। ईश्वरे अचञ्चलश्रद्धां भक्तिं च अस्मान् मनसि धारयेत् इति। मनसि ईश्वरे दृढविश्वासं धारयन्तः वयं सर्वे परमात्मनः वचनानि अनुसरामः।
भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्, करिष्ये वचनं तव, इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि, मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच, अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुग्रहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः, भो श्रीमन्नारायण, करिष्ये वचनं तव। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। श्रीमन्नारायण, करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण।
जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।